अहम् अपि भाषणं कृतवान्। तदा एका माता साक्षात् रोदनं करोति। रोदनम् अहम् अनन्तरं ज्ञातवान्, माता चिन्तितवती मम जीवने अहं संस्कृतं शृणोमि इति कल्पना अपि नासीत्। एतद् मम अद्य द्वितीय अनुभवः। बहुवर्षपूर्वम् अन्यः अपि एकः अनुभवः आसीत्। अहं संस्कृतेन यदा दूरवाण्यां सम्भाषणं करोमि स्म, वृद्धः रङ्गनाथमहोदय सदृशः वृद्धः रोदनं कृतवान्। सः उक्तवान्, अहं मम जीवने संस्कृतं शृणोमि, संस्कृतम् अवगच्छामि इति मम जीवने स्वप्नः आसीत्। मम जीवनस्य सन्ध्यासमये अहं संस्कृतं शृणोमि इति सः रोदनं कृतवान्। अस्माकम् इदानीं सौभाग्यम् इति चिन्तयामः वा दौर्भाग्यम् इति चिन्तयामः वा अहं न जानामि। या विदेशी भाषा सहस्राधिक किलोमीटर दूरे तेषां देशः, तां भाषां वयं रक्ते स्थापितवन्तः, आङ्ग्लभाषा। परन्तु या भाषा अस्माकं रक्ते एव अस्ति, अस्माकं हृदये नास्ति, मुखे नास्ति। एतद् एकरीत्या इदानीं संस्कृत संभाषण शिबिरं सर्वत्र चलति इति आनन्दस्य विषयः। परन्तु भारतदेशे एव संस्कृतं पाठनीयम् इति कालः आगतः, सः दुःखस्य विषयः। यस्मिन् भारते यः भारतदेशः ज्ञाननिमित्तं ज्ञानदेशः इति प्रसिद्धः आसीत्, यस्मिन् देशे ज्ञान परंपरा एव जीवति स्म, तस्मिन् देशे यत्र संस्कृतमेव लास्यं करोति स्म, नृत्यं करोति स्म हृदये मुखेषु, तस्मिन् देशे एव इदानीं 10 दिन संस्कृत शिबिर चालनं, तद्वारा इदानीं संस्कृत संभाषणम् इत्यपि खेदस्य विषयः। परन्तु खेदं कृत्वा वयं दुःखं न अनुभवामः। 30 वर्षपूर्वं 31 वर्षपूर्वं एवमेव स्थितिः आसीत् यत् संस्कृतम् इति न जीवति। संस्कृतम् एकवर्गस्य भाषा, संस्कृतं बहु कठिना भाषा इति एक विषयत्रयं जनानां मनसि आसीत्। संस्कृतं न जीवति, संस्कृतम् एकवर्गस्य भाषा, संस्कृतं बहु कठिना भाषा इति। 31 वर्ष पूर्वं 2 बालौ अथवा 3 तरुणाः तेषां तदा एव अध्ययनं समाप्तम् आसीत्। ते तरुणाः चिन्तितवन्तः, वयम् एतादृश आवनात्रयं निष्कासयामः। संस्कृतं सर्वेषां, संस्कृतम् एकवर्गस्य भाषा न, संस्कृतं सरलभाषा इति जनानां पुरतः गत्वा वदामः इति चिन्तनं कृतवन्तः। तस्य परिणामः अद्य संस्कृतभारती भारतस्य सर्वराज्येषु प्रतिनित्यं सम्भाषणशिबिरं चालयति। सामान्यतः 1 कोटि जनाः अस्माकं शिबिरे छात्ररूपेण आगताः। सामान्यतः इति कल्पनां कुर्मः। 30 वर्षेषु अद्य भारतस्य सर्वराज्येषु संस्कृतभारत्याः कार्यालयः अस्ति। 5,000 गृहेषु संस्कृतभाषां स्वल्पप्रमाणेन वा वदन्ति। संस्कृतगृहं यत्र माता पुत्रः पिता संस्कृतेन सम्भाषणं कुर्वन्ति। एतत् सर्वं साध्यम् अभवत्। एकं तु संस्कृतभारत्यां पूर्णकालिकः इति अस्ति, सः सर्वदा संस्कृतकार्यं करोति। परन्तु ततोपि अधिकं स्थानीयकार्यकर्तारः, ये प्रतिनित्यं स्वल्पसमयं वा संस्कृतार्थं यच्छन्ति, दास्यन्ति। यथा
पर्वतवर्धिनी भगिनी, सुदर्शन महोदयः, स्मिता भगिनी, विद्या भगिनी, हंसा भगिनी एतादृशाः स्थानीयकार्यकर्तारः अत्रैव जाताः, इल्लिंदले आदवरु अत्रैव जाताः, प्रेरणां प्राप्तवन्तः। प्रतिनित्यं टीवी कृते यः समयः दातव्यः संस्कृतस्य कृते ददाति। प्रतिनित्यं पार्श्वगृहे या माता अस्ति तया सह जल्पनकरणेन गच्छति, तं समयं संस्कृतार्थं ददाति। प्रतिनित्यम् अन्य कार्यार्थम् इम्पार्टेंट यद् नास्ति तादृश कार्यार्थं ददाति, तं समयम् इदानीं संस्कृत कार्यार्थं ददति। तादृशाः स्थानीय कार्यकर्तारः संभाषण शिबिरद्वारा आगताः। 10 दिनाभ्यन्तरे ನೀವು ಯಾವುದೇ ಭಾಷೆ ಸ್ವೀಕರೋತು, ಯತ್ಕಿಮಪಿ ಯಾಂ ಕಾಮಪಿ ಭಾಷಾಂ ಸ್ವೀಕರೋತು। अहमपि पूर्वं हैस्कूल मध्ये संस्कृतं पठितवान्, परन्तु तत्र कथम् आसीत्, रामः रामो रामाः, गच्छति गच्छतः गच्छन्ति, समाप्तं, वर्षत्रयं संस्कृतं समाप्तम्। अथवा कॉलेज लेवल आगतं चेत् बृहत् बृहत् नॉवेल अथवा पद्यस्य किञ्चित् अनुवादम् आङ्ग्लभाषायां कन्नडभाषायां पठामः, संस्कृतस्य अंक स्वीकरणमेव लाभः। परन्तु अत्र संस्कृतभारत्याः प्रयत्नकारणतः, संस्कृतनिष्ठानां परिश्रमकारणतः, त्यागकारणतः 10 दिनाभ्यन्तरे वयं संस्कृतेन स्वल्पं स्वल्पं वक्तुं शक्नुमः। अहं चिन्तयामि एतत् इदानीं शिबिरस्य समारोपः, परन्तु संस्कृतस्य समारोपः न, संस्कृतस्य आरम्भः। तर्हि अनुवर्तनं कथं करणीयम्? अहं चिन्तयामि सरलः मार्गः अस्ति। एकं तु अस्माकं गृहे यदि अन्यः अस्ति, गृहे मिनिमम रात्रिभोजनसमये संस्कृतं वदामः। रात्रिभोजनं संस्कृतेन सङ्कल्पं कुर्वः। सहस्राधिक गृहाणि सन्ति, ते सङ्कल्पं कृतवन्तः रात्रिभोजनं संस्कृतभोजनं प्रतिनित्यं। निश्चयेन तेन लाभद्वयम्। एकं, सर्वे मिलित्वा भोजनं कुर्वन्ति। प्रायः नगरे सर्वे मिलित्वा भोजनं न कुर्मः। यदि गृहे सङ्कल्पं कुर्मः, सर्वे मिलित्वा भोजनं कुर्मः, तथा प्रतिनित्यं नूतन पदं पठामः। तृतीयः विशिष्टः लाभः, अस्माकं भोजनसमये प्रायः टीवी दर्शनं भवति, तद् आफ् कुर्मः, तेन संस्कृतं वदामः, तेन संस्कृतगृहं भवति। नित्यं किञ्चित् किञ्चित् संस्कृतं वदामः चेत् भोजनसमये संस्कृतगृहं भवति। द्वितीयम्, अस्माकं दूरवाणी मध्ये अन्यः इदानीं प्रशान्तमहोदयस्य मित्रम् अस्ति, तेन सह प्रतिनित्यम् एकनिमेषं संस्कृतेन जल्पनं कुर्मः, सम्भाषणं कुर्मः। दूरवाणी मध्ये संस्कृतेन सम्भाषणं कुर्मः। एतत् बहु सरलतया कर्तुं शक्यते। अग्रिम स्टेप् अस्ति, 10 दिन शिबिरम् इदानीं समाप्तं नास्ति इति चिन्तयामः। सप्ताहे वीक्लि वन्, सप्ताहे एकवारम् अद्य निश्चयं कुर्वः, सप्ताहे एकवारं वयं पुनः मिलामः। सप्ताहे एकवारं शक्यते वा चिन्तनं कुर्मः। शिक्षिका विद्या भगिनी अथवा अन्या भगिनी आगच्छति, सप्ताहे एकवारं सम्भाषणं पठामः इति तृतीयपदम्। चतुर्थं कर्तुं शक्यते, अस्माकं करेस्पाण्डेन्स् कोर्स् अस्ति, सम्भाषण पत्रालयद्वारा संस्कृतशिक्षणम् इति। वयं तद् स्वीकृत्य केवलं 300 रूप्यकाणि दद्मः, पाठान् स्वीकुर्मः। तद् अपि पक्षे एकवारं, 15 डेस् मध्ये एकवारं वयम् अत्र तस्य अध्ययनं कुर्मः इति अन्ये घट्टः। अन्तिमम् एकं कर्तुं शक्यते, सरला इति एकं पुस्तकं, लघु पुस्तकमस्ति। सरला इति पुस्तकं वयं स्वीकुर्मः, प्रायः अत्र अस्ति, वयं तस्य अभ्यासं कुर्मः। किञ्चित् यदि पर्वतवर्धिनी भगिन्या सह, विद्या भगिन्या सह दूरवाण्या चर्चां कुर्मः चेत् अस्माकं सम्भाषणं तथा पठनं, स्वल्पं लेखनं, सर्वेषाम् अभ्यासः भवति। वयम् अद्य आरभ्य संस्कृतम् अस्माकं जीवनस्य एकः भागः इति स्वीकुर्मः। संस्कृतं मम जीवनस्य अंशः। मम जीवने संस्कृतम् आसीत्, मम हृदये संस्कृतम् आसीत्, मम रक्ते संस्कृतम् आसीत्। संस्कृतशिबिरकारणतः तद् बहिः आगतं, सुप्तम् आसीत्। तद् अत्र 10 दिनाभ्यन्तरे वयं बहिः आनीतवन्तः।
इदानीं संस्कृतामृतं वयं पीतवन्तः अग्रिमकार्यं संस्कृतामृतं पाययामः कुडिसोण तदर्थं किं करणीयं सरल उपायः संस्कृत संभाषण शिबिरस्य आयोजनं तद् बहु सरलं ट्विटर द्वारा अथवा ईमेल द्वारा अथवा मुखतः संस्कृत शिबिरस्य आयोजनं कर्तुं वयं प्रयत्नं कुर्मः संस्कृतस्य आयोजनं कुर्मः चेत् कदाचित् शिक्षकाः अपि लभ्यन्ते वयम् अद्य आरभ्य संस्कृत भारत्याः कार्यकर्तारः अद्य वयम् अत्र शिबिरे स्टूडेंट्स् छात्राः परन्तु अद्य आरभ्य इवत्तिनिंद वयं संस्कृत भारती कार्यकर्तारः संस्कृत भारती मध्ये शुल्कं स्वीकृत्य मेंबरशिप स्थापनं नास्ति अभ्यासः नास्ति संस्कृत भारती संघटने शुल्कं स्वीकृत्य मेंबरशिप भवान् 10 रूप्यकाणि ददातु 100 रूप्यकाणि ददातु भवान् संस्कृत भारती मेंबर इति व्यवस्था नास्ति अतः वयं संस्कृतेन संभाषणं कुर्मः संस्कृतस्य प्रचारं कुर्मः स्वल्पं दिने स्वल्प समयं संस्कृतार्थं दद्मः तेन वयं सर्वे संस्कृत भारती मेंबर जाताः निःशुल्कं मेंबर जाताः अद्य आरभ्य संस्कृतस्य कार्यं कुर्मः संस्कृतमेव चिन्तयामः संस्कृतेन स्वप्नं पश्यामः संस्कृतेन व्यवहारं कुर्मः जीवने संस्कृतम् आनयामः संस्कृतद्वारा अन्तिम अंशः संस्कृतद्वारा संस्कारः संस्कृतिः च आगच्छति अद्य घटनाद्वयम् अहं दृष्टवान् एकं तु वयम् अत्र विदेशी परिसरकारणतः प्रभावकारणतः वयं गृहे अपि अस्माकं जन्मदिनं केक् कर्तनद्वारा अथवा दीपस्य निर्वापणद्वारा जन्मदिनम् आचरामः भारतं नाम ज्ञानं प्रकाशः प्रकाशे रतः भारतदेशः ज्ञानम् इत्यस्य अन्य अर्थः दीपः प्रकाशः एव दीपस्य निर्वापणम् आफ् करणम् अस्माकं संस्कृतिः न अतः तादृश संस्कारं संस्कृतिं गृहे पाठयामः इदानीं सर्वत्र टीन एजर्स इति भवन्ति परन्तु इदानीं स्क्रीन एजर्स इति जाताः सर्वे स्क्रीन पृष्ठतः सन्ति मोबाइल स्क्रीन इंटरनेट एतद् कंप्यूटर स्क्रीन टीवी स्क्रीन इत्यादि स्क्रीन मध्ये अस्माकं इदानीं जीवनं गच्छत् अस्ति अस्माकं अग्रिम सन्तानं तत् तथा न भवेत् तदर्थं भारतस्य रक्षणं करणीयं तेन संस्कृतस्य रक्षणं करणीयं जीवन शिक्षणं प्राप्तव्यं संस्कृतं नाम जीवन दर्शनं संस्कृतं नाम जीवन शिक्षणं तस्य वयं केवलं भाषा न जीवन दर्शनं तस्य वयम् अद्य आरम्भं कृतवन्तः तस्य अनुवर्तनं कुर्मः इत्येव मम निवेदनम्